ओम हिरण्यशंगं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा भाषा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता जपुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वरुण्यै नमोऽद्यः यदपां क्रूरं यदमेध्यं यदशान् तदपगच्छदात् अध्याशनादीपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना च वमर्षत सोऽहमपापभिरजो निर्मुक्तो मुक्तकिल्बिजः नागस्य भ्रष्टमारोह्य गच्छेद् ब्रह्मत लोकता यस्ताब्दो वरुणः स पुनात्वघमर्षणः इमं मे गङ्गे यमुने सरस्वति श्रुतधृत्वमघुं सजता परुष्णिया अशेक्षया मरुद्वृधा वितस्तयाब्जिकेय प्रणया सुषोमया ऋतं च सत्यं चाभिधा तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवा दधि संवत्सरो अजायत होरात्राणि विदधद्विश्वस्य मिषतोमशे सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमतो सुवः यत्पृथिव्यागुं रजस्वमान्तरिक्ष विरोदसे इमागस्तदापो वरुणः पुनात्वघमर्षणः पुनन्त्वसव पुनात् वरुण पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृता लोकानेष मृत्य हिरण्मयम् यावा पृथिव्या हिरण्मयगुं सग् शतगुं सुवः सनस्वस्वगुं शिशाधि आर्द्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं मां जुहोमि स्वाहा अकार्यकार्यवकीर्णे सेनो भ्रूणः गुरुतल्पकः वर्णोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमि त्वमागुं रोदयस्व प्रवदन्ति धीराः अक्रान् समुद्र प्रथमे विधर्म जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत् सोमो वा वृधे सुपान इन्दुः ॐ शान्ति शान्ति शान्तिः हर नमः पार्वतीपतये हर हर महादेव ॐ सहना भवतो सहनो सह वीर्यङ्करवावहै ॐ शान्ति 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 ॐ भद्रं कर्णेभ्यः शृणुयाम देवाः स्थिरैरङ्गये सुष्ठुवागुं सस्तनोभिः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न साक्षोरिष्टनेमिः ॐ शान्ति शान्ति शान्तिः ॐ तच्छञ्योरावृणीमहे गातुं यज्ञपदये दैवीके स्वस्तिर स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे शं चतुष्पदे ॐ शान्ति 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 हर नमः पार्वतीपतये हर हर महादेव जय सद्गुरुस्वामी की जय